देव महादेव त्रिकालज्ञ महेश्वर करुणाकर देवेश भक्तानुग्रहकारक। अष्टोत्तरशतं लक्ष्म्याः श्रोतुमिच्छामि तत्त्वतः। देवि साधु महाभागे महाभाग्यप्रदायकम् सर्वैश्वर्यकरं पुण्य सर्वपापप्रणाशनम् सर्वदारिद्र्यशमनम् श्रवणाद्भुक्तिमुक्तिदम्। दुर्लभम् सर्वदेवानाम् चतुष्षष्टिकलास्पदम्। समस्तदेव संसेव्य मणिमाद्यष्टसिद्धिदम्। तव प्रीत्याद्य वक्ष्यामि समाहितमना शृणु। क्लीं बीजपदमित्युक्तम् शक्तिस्तु भुवनेश्वरी। ध्यानम् वन्दे पद्मकरां प्रसन्नवदनां सौभाग्यदां भाग्यदां हस्ताभ्यामभयप्रदां मणिगणैर्नानाविधैर्भूषिताम्। सरसिजनयने सरोजहस्ते धवलतरां शुकगन्धमाल्यशोभे। हरिः ॐ। प्रकृतिं विधृतिं विद्यां सर्वभूतहितप्रदाम्। वाचं पद्मालयां पद्मां शुचिं स्वाहां सुधां सुधाम्। अदितिं च दितिं दीप्तां वसुधां वसुधारिणीम्। अनुग्रहपरां बुद्धिमनघां हरिवल्लभाम्। नमामि धर्मनिलयां करुणां लोकमातरम्। पद्मोद्भवां पद्ममुखीं पद्मनाभप्रियां रमाम्। पुण्यगन्धां सुप्रसन्नां प्रसादाभिमुखीं प्रभाम्। चतुर्भुजां चन्द्ररूपाम् इन्दिरामिन्दुशीतलाम्। विमलां विश्वजननीं तुष्टिं दारिद्र्यनाशिनीम्। भास्करीं बिल्वनिलयां वरारोहां यशस्विनीम्। धनधान्यकरीं सिद्धिं स्त्रैण सौम्यां शुभप्रदम्। शुभां हिरण्यप्राकारां समुद्रतनयां जयाम्। विष्णुपत्नीं प्रसन्नाक्षीं नारायणसमाश्रिताम्। नवदुर्गां महाकालीं ब्रह्म विष्णु शिवात्मिकाम्। लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीं भासीभूतसमस्तदेववनितां लोकैकदीपाङ्कुराम्। मातर्नमामि कमले कमलायताक्षी श्रीविष्णुरित्कमलवासिनि विश्वमातः। त्रिकालं यो जपेद्विद्वान् षण्मासं विजितेन्द्रियः। देवी नाम सहस्रेषु पुण्यमष्टोत्तरं शतम्। भृगुवारे शतं धीमान् पठेद्वत्सरमात्रकम्। दारिद्र्यमोचनं नाम स्तोत्रमम्बा परं शतम्। भुक्त्वा तु विपुलान् भोगान् अन्ते सायुज्यमाप्नुयात्। पटंस्तु चिन्तयेद्देवीं सर्वाभरणभूषिताम्। प्रातः काले पठेन्नित्यं सर्वदुःखोपशान्तये। हरिः ओम्। शुक्लां वरधरं विष्णुं शशिवर्णं चतुर्भुजम्। यस्य द्विरदवक्त्राद्याः पारिषद्याः परशतम्। व्यासं वसिष्ठनप्तारं शक्तेः पौत्रमकल्मषम्। व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे। अविकाराय शुद्धाय नित्याय परमात्मने। यस्य स्मरणमात्रेण जन्म संसार बन्धनात्। ॐ विष्णवे प्रभविष्णवे। श्रुत्वा धर्मानशेषेण पावनानि च सर्वशः। श्रीयुधिष्ठिर उवाच। स्तुवन्तः कं कमर्चन्तः प्राप्नुयुर्मानवाः शुभम्। किं जपन्मुच्यते जन्तुः जन्म संसार बन्धनात्। जगत्प्रभुं देवदेवमनन्तं पुरुषोत्तमम्। तमेव चार्चयन्नित्यं भक्त्या पुरुषमव्ययम्। अनादिनिधनं विष्णुं सर्वलोकमहेश्वरम्। ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनम्। एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः। परमं यो महत्तेजः परमं यो महत्तपः। पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलम्। यतः सर्वाणि भूतानि भवन्त्यादियुगागमे। तस्य लोकप्रधानस्य जगन्नाथस्य भूपते। यानि नामानि गौणानि विख्यातानि महात्मनः। विष्णोर्नाम सहस्रस्य वेदव्यासो महान् ऋषिः। अमृतांशोद्भवो बीजं शक्तिर्देवकिनन्दनः। विष्णुं जिष्णुं महाविष्णुं प्रभविष्णुं महेश्वरम्। ॐ अस्य श्री विष्णोर्दिव्य सहस्रनाम स्तोत्र महामन्त्रस्य अनुष्टुप् छन्दः। अमृतांशोद्भवो भानुरिति बीजम्। उद्भवक्षोभणो देव इति परमो मन्त्रः। शार्ङ्गधन्वागदाधरै शस्त्रम् सामासामगस्सामेति कवचम् सुदर्शनः काल दिग्बन्धः श्रीमन्नारायण कैङ्कर्यरूपे श्री विष्णुसहस्रनाम पारायणे विनियोगः। क्षीरोदन्वत्प्रदेशे शुचिमणिविलसत्सैकते मौक्तिकानाम् मालाकृत्तासनस्थस्फटिकमणिनिभैः मौक्तिकैर्मण्डिताङ्गः भूः पादौ यस्य नाभिर्व्यदस्वनिलश्चन्द्रसूर्यौ च नेत्रे कर्णावाशा शिरोद्योर्मुखमपि दहनो यस्य वास्तेयमब्धिः। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गम्। मेघश्यामं पीतकौशेयवासं श्रीवत्साङ्गं कौस्तुभोद्भासिताङ्गम्। सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणम्। छायायां पारिजातस्य हेमसिंहासनोपरि चन्द्राननं च दुर्बाहुं श्रीवत्साङ्कितवक्षसम्। ॐ नमो भगवते वासुदेवाय। ॐ विश्वं विष्णुर्वषट्कारो भूतभव्यभवत्प्रभो। भूतात्मा परमात्मा च मुक्तानां परमा गतिः। योगो योगविदां नेता प्रधानपुरुषेश्वरः। सर्वः सर्वः शिवस्थाणुर्भूताधिर्निधिरव्ययः। स्वयंभुः शम्भुरादित्य पुष्कराक्षो महास्वनः। अप्रमेयो ऋषिकेशः पद्मनाभो मरप्रभुः। अग्राह्यः शाश्वतः कृष्णो लोहिताक्षप्रतर्दनः। ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः। ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः। सुरेशः शरणं शर्म विश्वरेता प्रजाभवः। अतः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरच्युतः। वसुर्वसुमनाः सत्यः समात्मा संमितः समः। रुद्रो बहुशिरा बभुर्विश्वयोनिः शुचिश्रवाः। सर्वगः सर्वविद्भानुर्विश्वक्सेनो जनार्दनः। लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतः। राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादितः। उपेन्द्रो वामनः प्रांशुरमोघः शुचिरूर्जितः। वैद्यो वैद्यः सदा योगी वीरः माधवो मधुः। महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः महेश्वासो महीभर्ता श्रीनिवासस्ततां गतिः मरीचित्तमनोहंसः सुपर्णो भुजगोत्तमः अमृत्युः सर्वदृक्सिंहः सन्धाता सन्धिमां स्थिरः गुरुर्गुरुतमो धामः सत्यः सत्यपराक्रमः अग्रणीर्ग्रामणी श्रीमान् न्यायो नेता समीरणः आवर्तनो निवृत्तात्मा संवृतः सम्प्रमर्दनः सुप्रसाद प्रसन्नात्मा विश्वसृट् विश्वभुग्विभुः असंख्येयो प्रमेयात्मा विशिष्टः शिष्टकृच्छुचिः वृषा हि वृषभो विष्णुर्वृषपर्वा वृषोदरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसु ओजस्तेजोद्धरः प्रकाशात्मा प्रतापनः अमृतांशुद्भवो भानुः शशबिन्दुः सुरेश्वरः भूतभव्यभवन्नाथः पवनः पावनो नलः युगादिकृद्युगावर्तो नैकमायो महाशनः इष्टो विशिष्टः शिष्टेष्टः शिखण्डी नौशो वृषः अच्युत प्रथितः प्राणः प्राणधो वासवानुजः स्कन्दः स्कन्धधरो धुर्यो वरधो वायुवाहनः अशोकस्तारणस्तारः शूरः शौरिर्जनेश्वरः पद्मनाभोरविन्दाक्षः पद्मगर्भः शरीरभृत् अतुलः शरभो भीमः समयज्ञो हविर्हरिः विक्षरो रोहितो मार्गो हेतुर्दामोदरः सहः उद्भवक्षोभणो देवः श्रीगर्भः परमेश्वरः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः रामो विरामो विरमो मार्गो नेयो नयो नयः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः पृथुः ऋतुः कालः परमेष्ठी परिग्रहः विस्तारस्थावरस्थानः प्रमाणं बीजमव्ययम् अनिर्विण्णस्थविष्ठो भूर्धर्मयूपो महामखः यज्ञ इज्यो महेन्द्रश्च क्रतुः सत्रं सतां गतिः सुव्रतः सुमुखः सूक्ष्मः सुकोशः सुगतः सुहृत् स्वापनः स्ववशोऽव्यापी नैकात्मानैककर्मकृत् धर्मगुब्धर्मकृद्धर्मी सतसक्षरमक्षरम् गभस्ति नेमिः सत्त्वस्थः सिंहो भूतमहेश्वरः उत्तरो गोपदिर्गोप्ता ज्ञानगम्यः पुरातनः सोमपोमृतपः सोमः पुरुजित्पुरुषत्तमः जीवो विनयिता साक्षी मुकुन्दो मितविक्रमः। राजो महार्हस्वाभाव्यो यदा मित्रप्रमोदनः। महर्षिः कपिलाचार्यः कृतज्ञो मेदिनीपतिः। महावराहो गोविन्दः सुषेणः कनकाङ्गदी। वेधास्वाङ्गोजितः कृष्णो दृढः सङ्कर्षणोच्युतः। भगवान् भगहानन्दी वनमाली हलायुधः। धन्वाखण्ड परशुर्दारुणो द्रविणप्रदः। निसामा सामगः साम निर्वाणं भेषजं भिषक्। शुभाङ्गः शान्तिदस्रष्टा कुमुदः कुवलेशयः। अनिवर्ती निवृत्तात्मा संक्षेप्ता क्षेमकृच्छिवः। श्रीरः श्रीश श्रीनिवास श्रीनिधि श्रीविभावनः। स्वच्छस्वङ्गः शतानन्दो नन्दिर्ज्योतिर्गणेश्वरः। उदीर्णः सर्वतश्चक्षुरनीशः शाश्वतस्थिरः। अर्चिस्मानर्चितः कुम्भो विशुद्धात्मा विशोधनः। कालनेमिनिहा वीरशौरिशूरजनेश्वरा। कामदेवः कामपालः कामी कान्तः कृतागमः। ब्रह्मण्यो ब्रह्मकृद्ब्रह्मा ब्रह्म ब्रह्मविवर्धनः। महाक्रमो महाकर्मा महातेजा महोरगा। स्तव्यस्तव प्रियस्तोत्रं स्तुतिस्तोतारणप्रिया। मनोजवस्तीर्थकरो वसुरेता वसुप्रदः। सद्गतिः सत्कृतिः सत्ता सद्भूतिः सत्परायणः। भूतावासो वासुदेवः सर्वासुनिलयो नलः। विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान्। एको नैकः सवः कः किं यत्तत्पदमनुत्तमम्। सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गदी। अमानी मानदो मान्यो लोकस्वामी त्रिलोकधृत्। तेजो विशोद्धिधरः सर्वशस्त्रभृताम्बरः। चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः। समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः। शुभाङ्गो लोकसारङ्गः सुतन्तुस्तन्तुवर्धनः। उद्भवः सुन्दरः सुन्दो रत्ननाभः सुलोचना। सुवर्णबिन्दुरक्षोभ्यः सर्ववागीश्वरेश्वरः। कुमुदः कुन्दरः कुन्दः पर्जन्यः पावनो नीलः। सुलभः सुव्रतः सिद्धः शत्रुजिच्छत्रुदापनः। सहस्रार्चिः सप्तजिह्वः सप्तैधाः सप्तवाहनः। अणुर्बृहत्कृशस्थूलो गुणभिर्निर्गुणो महान्। भारभृत्कथितो योगी योगीशः सर्वकामदः। धनुर्धरो धनुर्वेदो दण्डो दमयिता दमः। सत्त्ववान् सात्विकः सत्यः सत्यधर्मपरायणः। विहाय स गतिर्ज्योतिः सुरुचिर्हुत भुग्विभुः। अनन्तौत भुग्भोक्ता सुखदो नैकदोऽग्रजः। सनात् सनातनतमः कपिलः कपिरव्ययः। अरौद्रः कुण्डली चक्री विक्रम्योर्जितशासनः। अक्रूरः पेशलो दक्षो दक्षिणक्षमिणाम्बरः। उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः। अनन्तरूपो नन्दश्रीर्जितमन्निर्भयापः। अनादिभूर्भुवो लक्ष्मीः सुवीरो रुचिराङ्गदः। आधारनिलयो धाता पुष्पहासः प्रजागरः। प्रमाणं प्राणनिलयः प्राणभृत्प्राणजीवनः। भूर्भुवस्वस्तरुस्तारः सविता प्रपितामहः। यज्ञभृद्यज्ञकृद्यज्ञी यज्ञभुग्यज्ञसाधनः। आत्मयोनिः स्वयं जातो वैखानः सामगायनः। शङ्खवृन्नन्दकी चक्री शार्ङ्गधन्वागदाधरः। सर्वप्रहरणायुध ॐ नम इति। श्रीमान् नारायणो विष्णुर्वासुदेवोऽभिरक्षतु। श्रीमान् नारायणो विष्णुर्वासुदेवोऽभिरक्षतु। श्रीमान् नारायणो विष्णुर्वासुदेवोऽभिरक्षतु। इतीदं कीर्तनीयस्य केशवस्य महात्मनः। यैदं शृणुयान्नित्यं यश्चापि परिकीर्तयेत्। वेदान्तको ब्राह्मणः स्यात् क्षत्रियो विजयी भवेत्। धर्मार्थी प्राप्नुयात् धर्ममर्थार्थी चार्थमाप्नुयात्। भक्तिमान्यः सदोत्थाय शुचिस्तद्गतमानसः। यशः प्राप्नोति विपुलं ख्याति प्राधान्यमेव च। न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति। रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात्। दुर्गाण्यतितरत्याशु पुरुष पुरुषोत्तमम्। वासुदेवाश्रयो मर्त्यो वासुदेवपरायणः। न वासुदेव भक्तानामशुभं विद्यते क्वचित्। जन्ममृत्युजराव्याधिर्भयं नैवोपजायते। इमं स्तवमधीयान श्रद्धा भक्तिसमन्वितः। न क्रोधो न च मात्सर्यं न लोभो नाशुभामतिः। यौः चन्द्रार्कनक्षत्रं खं दिशो हुर्महोदधिः। ससुरासुरगन्धर्वं सयक्षोरगराक्षसम्। इन्द्रियाणि मनोबुद्धिः सत्त्वं तेजोबलं धृते। सर्वागमानामाचार प्रथमं परिकल्पते। ऋषयः पितरो देवा महाभूतानि धातवः। योगो ज्ञानं तथा साङ्ख्यं विद्या शिल्पादिकर्म च। चक्षुर्माद्भूतं पृथग्भूतान्यनेकशः। इमं स्तवं भगवतो विष्णोर्व्यासेन कीर्तितम्। विश्वेश्वरमजं देवं जगतः प्रभवाप्ययम्। न ते यान्ति पराभवमों नम इति। पद्मपत्र विशालाक्ष पद्मनाभसुरोत्तमा। श्रीभगवानुवाच। सोऽहमेकेन श्लोकेन स्तुत एव न संशयः। व्यास उवाच। सर्वभूतनिवासोऽसि वासुदेव नमोऽस्तु ते। पार्वत्युवाच। पठ्यते पण्डितैर्नित्यं श्रोतुमिच्छाम्यहं प्रभो। राम रामेति रामेति रमे रामे मनोरमे। श्रीराम राम रामेति रमे रामे मनोरमे। श्रीराम राम रामेति रमे रामे मनोरमे। श्रीराम नाम वरानन ओम नम इति। नमोऽस्त्वनन्ताय सहस्रमूर्तये सहस्रपादाक्षिशिरोरुपाहवे। सहस्रकोटियुगधारिण ओम नम इति। यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः। श्रीभगवानुवाच। येषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम्। धर्म संस्थापनार्थाय संभवामि युगे युगे। संकीर्त्य नारायण शब्दमात्रं विमुक्त दुःखाः सुखिनो भवन्ति। तत्सर्वं क्षम्यतां देव नारायण नमोऽस्तुते। नारायण वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणाय समर्पयामि। श्रीराघवाय।